शेखरः इति कश्चन उद्योगी एकस्मिन् कार्यालये कार्यं करोति स्म। तस्य कार्यालयस्य पुरतः प्रतिदिनम् एकस्मिन्नेव स्थाने उपविश्य कश्चन भिक्षुकः भिक्षां याचते स्म। एकदा मासस्य प्रथमे दिनाङ्के शेखरः वेतनं स्वीकृत्य गच्छन् आसीत्। गमनवेलायां तस्य दृष्टिः तस्मिन् भिक्षुके पतिता। सद्यः सः शेखरः तत्र गत्वा 5,000 रूप्यकाणि स्वीकृत्य तस्मै भिक्षुकाय अदात्। सः भिक्षुकः 5,000 रूप्यकाणि प्राप्य आनन्दातिशयेन अश्रुपूर्णनेत्राभ्यां शेखरस्य पादौ गृहीत्वा स्वकीयं कार्तज्ञं प्रकटयामास। एवमेव शेखरः प्रतिमासस्य प्रथमे दिनाङ्के तस्मै भिक्षुकाय 5,000 रूप्यकाणि ददाति स्म। एवमेव कालो गच्छति। इदानीं सः भिक्षुकः धन्यवादान् न ज्ञापयति, धन्यवादान् न वदति। तस्य मनसि कार्तज्ञभावनायाः लोपः दृश्यते स्म। तत् परिशीलितवान् शेखरः। एकदा एकस्मिन् मासस्य प्रथमे दिनाङ्के शेखरः तस्मै भिक्षुकाय केवलं 3,000 रूप्यकाण्येव दत्तवान्। तदा भिक्षुकः तम् अपृच्छत्, अयि भोः महाशय, प्रतिमासं भवान् 5,000 रूप्यकाणि ददाति स्म। अस्मिन् मासे किं जातं? केवलं 3,000 रूप्यकाण्येव ददाति, कारणं किम् इत्यपृच्छत्। तदा शेखरः अवोचत्, अयि भोः, अस्मिन् मासे मम पुत्रस्य जन्मदिनं वर्तते, अतः नूतनवस्त्राणि क्रेतव्यानि वर्तन्ते। अस्माकं गृहे व्ययः क्रमशः वर्धते, अतः एव अहं 3,000 रूप्यकाण्येव दातुं समर्थः इत्यवोचत्। तत् श्रुत्वा भिक्षुकः, अयि भोः, 5,000 रूप्यकाणि मदीयानि वर्तन्ते। मदीयं धनं स्वीकृत्य तव पुत्राय नूतनवस्त्राणि क्रेतुम् इच्छति वा इति तम् अपृच्छत्। शेखरः तं दृष्ट्वा ततः निर्गतवान्। कथा तु अत्यन्तं लघ्वी वर्तते। अस्याः कथायाः नीतिः, यदा वयम् अन्येभ्यः साहाय्यं कुर्मः तदानीं